सद्यदेवाय धीमहि तन्न न सर्व ब्रह्मणस्पत आनशृण्वन्नो देभ्यस्येत सादनम् प्रणो देवे सरस्वते वाचेभ्यवाचि देवेनावित्रयवतु गणेशाय नमः जाय धनमो मध्यमाय चापगल्भाय धनमो जगन्याय च बुद्धिगाय दोभ्याय च प्रतिसर्व्याय धनमो याम्याय च सेम्याय धनम उर्वर्याय च कल्याय धनमश्लोक्याय चावसान्याय जनमो धन्याय च कक्षाय जनमश्रवाय च प्रतिश्रवाय जनम आशुषेणाय चाशुरनाय च नमः शूराय चापविन्दने च नमो वर्णिने च वरुदिने च नमो बिल्मिने च कवचिने च नमः नमो दन्दुख्याय दाहन्याय जनमो तृष्णवेदप्रविजाय जनमोद्भूताय च प्रहिताय जनमो निरङ्गिने तेषु हिमदे जनमस्तीक्ष्णेशवेदायुदिने जनम स्वायुधाय त सुजन्मने जनमश्रुग्राय जत्याय जनम पाट्याय च नेप्याय जनमसूत्याय सरस्याय जनमो ज्ञात्याय य्याय च भट्याय तनमो वश्याय च मश्याय तनमो मेक्याय च विद्युत्याय जनम ईद्रियाय च नप्याय जनमो वात्याय च केश्याय जनमो वास्तव्याय च वास्तुपाय च शोपतये च नमो उक्राय च धीमये च नमो अक्रेवदाय च धूरेवदाय च नमो अंदरे वृक्षे यो हरिकेशये यो नमस्ताराय नमशं भवेचपयोपवेच नम शंकराय च मयस्कराय च नमशिवाय च शिवतराय च नमो

लोहिता येषाम् पुरुषाणाम् येषाम् पशूनाम् हेर्मारोम् किञ्चन मद यादे रुद्र शिवा तनो शिवा विश्वागपेशति पदे विश्वम् ग्रामे अस्मिन्ननादुरम् मृडानो रुद्रो तनो वयस्कृति क्षयत्ते राय तमसा विदेवदे मानो महान्तभुतमानो अर्पकम् मान उक्षन्तभुतमान मानो मथे पितरं मोद मातरं वो रुद्ररीर्षः मानस्तो केतन हे मान आयुषि मानो कुषु मानो अश्वेषु रीर्षः वीरान्मानो रुद्रमाभितोपतिर्हविष्मन्तो नमसा विदे आरात कुरु शक्ने शयद्य सु नमस्मे ते अस्तु

भद्रं च मे श्रेयश्च मे वस्यश्च मे यशश्च मे मधश्च मे द्रविणं च मे गन्धा च मे भक्ता च मे क्षेमश्च मे त्रिभिश्च मे विश्वं च मे मघश्च मे सम्मिष्ठमे न्यात्रम च मेसोस्यमे प्रसोस्यमे सिरंञमे दनस्तवरदं च मे अमृदं च मे अक्षमञ्जमे नामयश्च मे देवादुश्च मे धीर्धायुक्तञ्च मे शान्ति समस्तलोगा ब्रह्मानन्दं